शतमिन्नु शरदो अन्ति देव जतरा नः सकल जरसन्तनो नाम पुत्रासो यत्र पितारो भवन्ति मानो मधियारीरिकतरदुगन्तो अदर्शिभ्यो न अदिति अन्तरिक्रियमदर्शि माता सपिता सपुत्रः दिव्ये देवा अदर्शि पञ्चजनः मदर्शि जातमदर्शि जानि त्वं मां यो शान्तिरन्तरिक्रियत्वं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वेदेवाः शान्ति ब्रह्म शान्ति सर्वज्ञ शान्ति शान्तिर्शान्तिः साम शान्तिरेधि ॐ शान्ति शान्ति शान्तिः असतो मा सद्गम